सुखदम् केवलम् ज्ञानमूर्तिम् द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम् एकम् नित्यम् विमलमचलम् सर्वधी साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुम् तम् नमामि। काषायवस्त्रम् करदण्डधारिणम् कमण्डलम् पद्मकरेण शङ्खम् चक्रम् गदाभूषितभूषणाढ्यम् श्रीपादराजम् शरणम् प्रपद्ये। श्रीगणेशाय नमः। श्रीदत्तात्रेयाय सच्चिदानन्दाय सर्वान्तरात्मने सद्गुरवे परब्रह्मणे नमः। कदाचित् शङ्कराचार्यश्चिन्तयित्वा दिवाकरम् किं साधितम् मया लोके पूजया स्तुतिवन्दनैः बहुकाले गते तस्य दत्तात्रेयात्मको मुनिः स्वप्ने प्रदर्शयामास सूर्यरूपमनुत्तमम् उवाच शङ्करम् तत्र पदद्रूपमधारयत् प्राप्यसे त्वम् सर्वसिद्धिकारणम् स्तोत्रमुत्तमम् उपदेक्ष्ये दत्तनाम सहस्रम् देवपूजितम् दातुम् वक्तुमशक्यम् च रहस्यम् मोक्षदायकम् जपेषु पुण्यतीर्थेषु चान्द्रायणशतेषु च यज्ञव्रतादिदानेषु सर्वपुण्यफलप्रदम् शतवारम् जपे नित्यम् कर्म सिद्धिर्न संशयः एकेनोच्चारमात्रेण तत्स्वरूपम् लभे नरः योगत्रयम् च लभते सर्वयोगान्न संशयः मातृपितृगुरूणाम् च हत्या दोषो विनश्यति अनेन यत्किमित्युक्त्वा रौरवम् नरकम् व्रजेत् पठितव्यम् श्रावितव्यम् श्रद्धा भक्तिसमन्वितैः सङ्करीकृतपापैश्च मालिनीकरणैरपि पापकोटिसहस्रैश्च मुच्यते नात्र संशयः यद्गृहे संस्थितम् स्तोत्रम् दत्तनाम सहस्रकम् सर्ववश्यादिकर्माणि समुच्चार्य जपे ध्रुवम् तत्तत्कार्यम् च लभते मोक्षवान् योगवान् भवेत्। अस्य श्रीदत्तात्रेय सहस्रनाम स्तोत्रमन्त्रस्य ब्रह्म ऋषिः अनुष्टुप् छन्दः श्रीदत्तपुरुषः परमात्मा देवता ॐ हंस हंसाय विद्महे इति बीजम् सोऽहम् सोऽहम् च धीमहि इति शक्तिः हंसः सोऽहम् च प्रचोदयात् इति कीलकम् श्रीपरमपुरुष परमहंस परमात्म प्रीत्यर्थे जपे विनियोगः ध्यानम् बालार्कप्रभमिन्द्रनीलजहिलम् भस्माङ्गरागोज्ज्वलम् शान्तम् नादविलीनचित्तपवनम् शार्दूलचर्माम्बरम् ब्रह्माद्यैः सनकादिभिः परिवृतम् सिद्धैर्महायोगिभिः दत्तात्रेयमुपास्महे हृदि मुदा ध्येयम् सदा योगिना। श्रीमान् देवो विरूपाक्षो पुराणपुरुषोत्तमः
ब्रह्मा परो यतीनाथो दीनबन्धुः कृपानिधिः सारस्वतो मुनिर्मुख्यस्तेजस्वी भक्तवत्सलः धर्मो धर्ममयो धर्मी धर्मदो धर्मभावनः भाग्यदो भोगदो भोगी भाग्यवान् भानुरञ्जनः भास्करो भयः भर्ता भावभूर्भवतारणः कृष्णो लक्ष्मीपतिर्देवः पारिजातापहारकः सिंहादिनिलयः शम्भुर्व्यकटाचलवासकः कोल्लापुरः श्रीजपवान् माहुरार्जितभिक्षुकः सेतुतीर्थविशुद्धात्मा रामध्यानपरायणः रामार्चितो रामगुरु रामात्मा रामदैवतः श्रीरामशिष्यो रामज्ञो रामैकाक्षरतत्परः श्रीराममन्त्रविख्याता राममन्त्राब्धिपारगः रामभक्तो रामसखा रामवान् रामहर्षणः अनसूयात्मजो देवदत्तश्चात्रेयनामकः सुरूपः सुमतिप्राज्ञः श्रीदो वैकुण्ठवल्लभः विरजस्थाननः श्रेष्ठः सर्वो नारायणः प्रभुः कर्मज्ञः कर्मनिरतः नृसिंहो वामनोच्युतः कविकाव्यो जगन्नाथो जगन्मूर्तिरनामयः मत्स्यकूर्मो वराहश्च हरिकृष्णो महास्मयः रामो रामो रघुपतिर्बुद्धः कल्की जनार्दनः गोविन्दो माधवो विष्णुः श्रीधरो देवनायकः त्रिविक्रमः केशवश्च वासुदेवो महेश्वरः सङ्कर्षणः पद्मनाभो दामोदर परशुचिः श्रीशैलवनचारी च भार्गवस्थानकोविदः अहोबिलनिवासी च स्वामी पुष्करणी प्रियः कुम्भकोणनिवासी च काञ्चीवासी रसेश्वरः रसानुभोक्ता सिद्धेशः सिद्धिमान् सिद्धवत्सलः सिद्धरूपः सिद्धविधिः सिद्धाचार प्रवर्तकः रसाहारो विषाहारो गन्धकादिप्रसेवकः योगी योगपरो राजा धृतिमान् मतिमान् सुखी बुद्धिमान् नीतिमान् बालो ह्युन्मत्तो ज्ञानसागरः योगिस्तुतो योगिचन्द्रो योगिवन्द्यो यतीश्वरः योगादिमान् योगरूपो योगीशो योगिपूजितः काष्ठयोगी दृढप्रज्ञो लम्बिका योगवान् दृढः केचरश्च पूषा रश्मिवान् भूतभावनः ब्रह्मज्ञः सनकादिभ्यः श्रीपतिः कार्यसिद्धिमान् स्पृष्टा सृष्टविहीनात्मा योगज्ञो योगमूर्तिमान् मोक्षश्री मोक्षदो मोक्षी मोक्षरूपो विशेषवान् सुखप्रदः सुखः सौख्यः सुखरूपः सुखात्मकः रात्रिरूपो दिवारूपः सन्ध्यात्मा कालरूपकः कालकालविवर्णश्च बालप्रभुरतुल्यकः सहस्रशीर्षा पुरुषो वेदात्मा वेदपारगः सहस्रचरणोऽनन्तः सहस्राक्षो जितेन्द्रियः स्थूलसूक्ष्मो निराकारो निर्मोहो भक्तमोहवान् महीयान् परमाणुश्च जितक्रोधो भयापः योगानन्दप्रदाता च योगो योगविशारदः नित्यो नित्यात्मवान् योगी नित्यपूर्णो निरामयः दत्तात्रेयो देवदत्तो योगी परमभास्करः अवधूतः सर्वनाथः सत्कर्ता पुरुषोत्तमः ज्ञानी लोकविभुक्तान्तः शीतोष्णः समबुद्धकः विद्वेषी जनसंहर्ता धर्मबुद्धिर्विचक्षणः नित्यतृप्तो विशोकश्च द्विभुजः कामरूपकः कल्याणोऽभिजनो धीरो विशिष्टः सुविचक्षणः श्रीभागवतार्थज्ञो
विशेषवान् अष्टादश पुराणज्ञः षड्दर्शन विजृम्भकः निर्विकल्पः सुरश्रेष्ठो युक्तमो लोकपूजितः गुणातीतः पूर्णगुणे ब्रह्मण्यो द्विजसंवृतः दिगम्बरो महाज्ञेयो विश्वात्मात्मपरायणः वेदान्तश्रवणो वेदी कलावान् निष्कलत्रवान् मितभाष्यमिताभाषी सौम्यो रामो जयः शिवः सर्वजित् सर्वतो भद्रो जयकाङ्क्षी सुखावहः प्रत्यर्थि कीर्ति संहर्ता मन्दराचितपादुकः वैकुण्ठवासी देवेशो विरजस्थानमानसः श्रीमेरुनिलयो योगी बालार्कसमकान्तिमान् रक्ताङ्गश्यामलाङ्गश्च बहुवेशो बहुप्रियः महालक्ष्म्यन्नपूर्णेशः स्वधाकारो यतीश्वरः स्वर्णरूपः स्वर्णदायी मूलिकायन्त्रकोविदः अनीतमूलिकायन्त्रो भक्ताभीष्टप्रदो महान् शान्ताकारो महामायो माहुरस्थो जगन्मयः बद्धासनश्च सूक्ष्माक्षी मिताहारो निरुद्यमः ध्यानात्मा ध्यानयोगात्मा ध्यानस्थो ध्यानसत्प्रियः सत्यध्यानसत्यमयः सत्यरूपो निजाकृतिः त्रिलोकगुरुरेकात्मा भस्मोद्धूलितविग्रहः प्रिया प्रियसमपूर्णो लाभालाभसमप्रियः सुखदुःखसमो ह्रीमान् हिताहितसमःपरः गुरुर्ब्रह्मा च विष्णुश्च महाविष्णुः सनातनः सदाशिवो महेन्द्रश्च गोविन्दो मधुसूदनः कर्ता कारयिता रुद्रः सर्वचारी तु याचकः सम्पत्प्रदो वृष्टिरूपो मेघरूपस्तपप्रियः तपोमूर्तिस्तपो राशिस्तपस्वी च तपोधनः तपोमयस्तपः शुद्धो जनको विश्वसृग्विधिः तपःसिद्धस्तपः साध्यस्तपकर्ता तपःक्रतुः तपः शमस्तपः कीर्तिस्तपोदारस्तपोत्ययः तपोरेतस्तपो ज्योतिस्तपात्मा चान्द्रिनन्दनः निष्कल्मषो निष्कपटो निर्विघ्नो धर्मभीरुकः वैद्युतस्तारकः कर्म वैदिको ब्राह्मणो यतिः नक्षत्रतेजो दीप्तात्मा परिशुद्धो विमत्सरः जटी कृष्णाजिनपदो व्याघ्रचर्मधरो वशी जितेन्द्रियश्चिरवासी शुक्लवस्त्राम्बरो हरिः चन्द्रानुजश्चन्द्रमुखः शुकयोगी वरप्रदः दिव्ययोगी पञ्चतपो मासर्तु वत्सराननः भूतज्ञो वर्तमानज्ञ एवज्ञो धर्मवत्सलः प्रजाहितः सर्वहितो निन्द्यो लोकवन्दितः आकुञ्चयोगसम्बद्धो मलमूत्ररसादिकः कनकीभूतमलवान् राजयोगविचक्षणः शकटादिविशेषज्ञो लम्बिकानीति तत्परः प्रपञ्चरूपी बलवान् एककौपीनवस्त्रकः दिगम्बरस्वोत्तरीयः सजटः सकमण्डलुः निर्दण्डश्चासिदण्डश्च स्त्रीवेषपुरुषाकृतिः तुलसीकाष्ठमाली च रौद्रस्फटिकमालिकः निर्मालिकः शुद्धतरः स्वेच्छा अमरवान् परः ऊर्ध्वपुण्ड्रस्त्रिपुण्ड्राङ्गो द्वन्द्वहीनः सुनिर्मलः निर्जटः सजटो हेयो भस्मशायी सुभोगवान् मूत्रस्पर्शो मलस्पर्शो जातिहीनः सुजातिकः अभक्ष्य भक्षो निर्भक्षो जगद्वन्दितदेहवान् भूषणो दूषणः समः कालाकालो दयानिधिः बालप्रियो बालरुचिर्बालवानदिबालकः बालक्रीडो बालरतो बालसङ्घवृतो बली बाललीला विनोदश्च कर्णाकर्षणकारकः
त्रयानीतवनिक्तन्यो गुणसूपादिभक्षकः बालभद्गीतसंहृष्टो मुष्टियुद्धकरश्चलः अदृश्यो दृश्यमानश्च द्वन्द्वयुद्धप्रवर्तकः पलायमानो बालाढ्यो बालहासः सुसङ्गतः प्रत्यागत पुनर्गच्छन् चक्रवद्गमनाकुलः चोरवद्धृतसंवत्सो जनतार्तिकदेहवान् प्रहसन् प्रवदन् दत्तो दिव्यमङ्गलविग्रहः मायाबालश्च मायावी पूर्णलीलो मुनीश्वरः माहुलेशो विशुद्धात्मा यशस्वी कीर्तिमान् युवा सविकल्पः सच्चिदाभो गुणवान् सौम्यभावनः पिनाकी शशिमौली च वासुदेवो दिवस्पतिः सुशिरः सूर्यतेजश्च श्रीगम्भीरोष्ट उन्नतिः दशपद्मा त्रिशीर्षश्च त्रिभिर्व्याप्तो द्विशुक्लवान् त्रितमश्च त्रिदात्मश्च त्रिलोकश्च त्रयम्बकः चतुर्द्वन्द्वस्त्रियवनस्त्रिकामोऽहं सवाहनः चतुष्कलश्चतुर्दं श्रीगतिः शम्भुप्रियाननः चतुर्मतिर्महादंश्रो वेदाङ्गो चतुराननः पञ्चशुद्धो महायोगी महाद्वादशवानकः चतुर्मुखो नरतनुर्हृदयश्चाष्टवंशवान् चतुर्दश समद्वन्द्वो मुकुराङ्गो दशांशवान् वृषाङ्गो वृषभारूढश्चन्द्रतेजः सुदर्शनः सामप्रियो महेशानश्चिदाकारो नरोत्तमः दयावान् करुणापूर्णो महेन्द्रः समहेश्वरः वीरासनसमासीनो रामो रामपरायणः इन्द्रो वह्निर्यमत्कालो निर्वृतिर्वरुणो यमः वायुश्च रुद्रश्चेशानो लोकपालो महायशः यक्षगन्धर्वनागाश्च किन्नरः शुद्धरूपकः विद्याधरश्चाधिपतिश्चारणः पन्नगेश्वरः चण्डिकेश प्रचण्डश्च घण्टानादरतः प्रियः वीणाध्वनिर्वैनतेयो नारदस्तुम्बुरुर्हरः वीणा प्रचण्ड सौन्दर्यो राजीवाक्षश्च मन्मतः चन्द्रो दिवाकरो गोपः केसरी सोमसोदरः सनकः शुकयोगी च नन्दी षण्मुखरागतः गणेशो विघ्नराजश्च चन्द्राभो विजयो जयः अतीतकालचक्रश्च तामसः कालदण्डवान् विष्णुचक्रस्त्रिशूलेन्द्रो ब्रह्मदण्डो विरुद्धकः ब्रह्मास्त्ररूपो सत्येन्द्र कीर्तिमान् गोपतिर्भवः वसिष्ठो वामदेवश्च जाबाली कण्वरूपकः संवर्तरूपो मोद्गल्यो मार्कण्डेयश्च काश्यपः त्रिजडो गार्ग्यरूपी च विश्वनाथो महोदयः त्वष्टा निशाकरः कर्म काश्यपश्च त्रिरूपवान् जमदग्निः सर्वरूपः सर्वनादो यतीश्वरः अश्वरूपी वैद्यपतिर्गरकण्ठोऽम्बिकार्चितः चिन्तामणिः कल्पवृक्षो रत्नादिर्मुदधिप्रियः महामण्डूकरूपी च कालाग्निः समविग्रहः आधारशक्तिरूपी च कूर्मपञ्चाग्निरूपकः क्षीरार्णवो महारूपो वराहश्च धृतामनिः ऐरावतो जनः पद्मो वामनः कुमुदात्मवान् पुण्डरीकः पुष्पदन्तो मेघच्छन्नो भ्रचारकः सितोत्पलाभो द्युतिमान् दृढो रस्तः सुराचितः पद्मनाभः सुनाभश्च दशशीर्षशतोदरः अवाङ्मुखो पञ्चवक्त्रो रक्षाख्यात्मादिरूपकः स्वर्णमण्डलसञ्चारी वेदिस्तः सर्वपूजितः स्वप्रसन्न प्रसन्नात्मा स्वभक्ताभिमुखो मृदुः अवाहितः संविजो वरदो ज्ञानवस्थितः शालिग्रामात्मको ध्यातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पाद्यतुष्टश्चाचार्यार्चितपादुकः पञ्चामृतस्नानविधिः शुद्धोदकसुसञ्चितः गन्धाक्षतः सुसम्प्रीतः पुष्पालङ्कारभूषणः
अङ्गपूजा प्रियः सर्वो महाकीर्तिर्महाभुजः नाम पूजा विशेषज्ञः सर्वनामस्वरूपकः धूपितो दिव्यधूपात्मा दीपितो बहुदीपवान् बहुनैवेद्य संहृष्टो नीराजन विराजितः सर्वातिरञ्जितानन्दः सौख्यवान् धवलार्जुनः विरागो निर्विरागश्च यज्ञाचार्गो विभूतिकः उन्मत्तो भ्रान्तचित्तश्च शुभचित्तः शुभाहुतिः सुरैरिष्टो लघिष्ठश्च बलिष्ठो बहुदायकः महिष्ठः सुमहौजाश्च बलिष्ठः सुप्रतिष्ठितः काशी गङ्गाम्बुमध्यश्च कुलश्रीमन्त्रजापकः चिपुरान्वितबालश्च सर्वाललिप्तभूतिकः अनादिनिधनो ज्योतिर्भागवाद्यः सनातनः तापत्रयोपशमनो मानवासो महोदयः ज्येष्ठश्रेष्ठो महारौद्रः कालमूर्तिः सुनिश्चयः ऊर्ध्वः समूर्ध्वलिङ्गश्च हिरण्यो हेमलिङ्गवान् सुवर्णः स्वर्णलिङ्गश्च दिव्यमूर्तिर्विमस्पतिः दिव्यलिङ्गो भवो भव्यः सर्वलिङ्गस्तु सर्वतः शिवलिङ्गः शिवो मायोज्ज्वलस्थूलज्ज्वललिङ्गवान् आत्मा चैवात्मलिङ्गश्च परमो लिङ्गपारगः सोमः सूर्यः सर्वलिङ्गः पाणियन्त्रः पवित्रवान् सद्यो जातस्तपोरूपो भवोद्भवानीश्वरः तत्सविद्रूप सविता वरेण्यश्च प्रचोदयात् दूरदृष्टिर्दूरगतो दूरश्रवणदर्पितः योगपीठस्थितो विद्वान् नमस्कारितदासभः नमस्कृतशृणश्चापि वज्रकुष्ट्यादिभीषणः ज्वलन्मुखप्रतीवाणी सकड्भो द्राविडप्रजः पशुघ्नश्च रसोन्मत्तो रसोर्ध्वमुखरञ्जितः रसप्रियो रसात्मा च रसरूपी रसेश्वरः रसादिदैवतो भौमो रसाङ्गो रसभावनः रसोन्मदो रसकरो रसेन्द्रो रसपूजकः रससिद्धः सिद्धरसो रसद्रव्यो रसोन्मुखः रसाङ्कितो रसापूर्णो रसदो रसिको रसी गन्धकादस्तालकादो गौरस्फटिकसेवनः कार्यसिद्धः कार्यरुचिर्बहुकार्यो न कार्यवान् अभेदी जनकर्ता च शङ्खचक्रगदाधरः कृष्णाजिनकिरीटी च श्रीकृष्णाजिनकञ्चुकः मृगयायी महेन्द्रश्च गजरूपी गजेश्वरः दृढव्रतः सत्यवादी कृतज्ञो बलवान् बलः गुणवान् कार्यवान् दान्तः कृतशोभो दुरासदः सुकालो भूतनिहितः समर्थश्चाण्डनायकः सम्पूर्णदृष्टिरक्षुब्धो जनकप्रियदर्शनः नियतात्मा पद्मधरो ब्रह्मवाञ्छानुसूयकः उञ्चवृत्तिरनीशश्च राजभोगी सुमालिकः सुकुमारो जराहीनो चारघ्नो मञ्जुलेक्षणः सुपादस्वङ्गुलीकश्च सुजङ्गः सुभजानुकः शुभोरुशुभलिङ्गश्च सुनाभो जगनोत्तमः सुपार्श्वः सुस्तनो नीलः सुवक्षश्च सुजानुकः नीलग्रीवो महास्कन्धो सुभुजो दिव्यजङ्गकः सुहस्तरेको लक्ष्मीवान् दीर्घपृष्ठो यतिश्चलः उन्मीलितोन्मीलितश्च विशालाक्षश्च शुभ्रकः शुभमध्यः शुभालश्च सुशिरानीलरोमकः बिम्बोष्टः शुभ्रदन्तश्च विद्युज्जिह्वा सुतालकः दीर्घनासः सुधाम्राक्षः सुकपोलः सुकर्णकः विशिष्टग्रामनिस्कन्दः शिशिवर्णो विभावसुः कैलासेशो विचित्रज्ञो वैकुण्ठेन्द्रो विचित्रवान् मनसेन्द्रश्चक्रवालो महेन्द्रो मन्दराधिपः मलयो विन्ध्यरूपश्च हिमवान् मेरुरूपकः सुवेशो नव्यरूपात्मा मैनाको गन्धमादनः सिंहाचलश्च वेदाद्री श्रीशैलक्रकचात्मकः नानाचलश्चित्रकूटो दुर्वासो पर्वतात्मजः यमुना कृष्णवेणीशो भद्रेशो गौतमीपतिः गोदावरीशो गङ्गात्मा शोणकः कौशिकीपतिः
नर्मदेशस्तु कावेरी ताम्रपर्णीश्वरो जटी सरिद्रूपो नदात्मा च समुद्रा सरिदीश्वरः प्रादिनीशः पावनीशो नलिनीशः सुचक्षुमान् सिता नदीपतिः सिन्धुरेवेशी मुरलीपतिः लवणेक्षुः क्षीरनिधिः सुराब्धिः सर्पिरम्बुधिः दयाब्धिः शुद्धजलधिस्तत्त्वरूपी धनाधिपः भूपालमधुरागज्ञो मालवीरागकोविदः पौण्ड्रक्रियाढ्य श्रीरागो नानारागार्णवान्तकः वेदादिरूपो ह्रीङ्रूपो भ्रूङ्रूपक्लीम्बिकारकः भ्रूमयः क्लीमयो प्रज्ञो हुम्मयः क्रोमयो भटः भीमयो लुङ्मयो लाङ्गो गम्मयः खम्मयः खगः खम्मयो ञम्मयश्चाङ्गो बीजाङ्गो बीजजम्मयः जङ्करः शङ्करष्टङ्गो डङ्करो डङ्करोणुकः टङ्करस्तङ्करस्तुङ्गो द्रामुद्रारूपकः सुदः दक्षो दण्डी दानवग्नो अप्रतिद्वन्द्ववामदः धम्रूपाणम् स्वरूपश्च पङ्कजाक्षश्च खम्मयाः महेन्द्रो मधुभोक्ता च मन्दरेतास्तु भम्भयः रम्मयो रिङ्करो रङ्गो लङ्करः पम्मया शूरः शङ्करः षण्मुखो हंसः शङ्करः शङ्करोक्षयः ओमित्येकाक्षरात्मा च सर्वबीजस्वरूपकः श्रीकरः श्रीपदः श्रीशः श्रीनिधिः श्रीनिकेतनः पुरुषोत्तमः सुखी योगी दत्तात्रेयो हृदि प्रियः तत्संयुतः सदा योगी धीरतन्त्रः सुसाधकः पुरुषोत्तमो यदि श्रेष्ठो दत्तात्रेयः सखीत्ववान् वसिष्ठवामदेवाभ्याम् दत्तः पुरुषवीरितः यावत् तिष्ठते ह्यस्मिन् तावत् तिष्ठति तत्सुखः यैदम् शृणुयात् नित्यम् ब्रह्म सायुज्यताम् व्रजेत् भुक्तिमुक्तिकरम् तस्य नात्र कार्यविचारणा आयुष्मत्पुत्रपौत्रांश्च दत्तात्रेय प्रदर्शयेत् धन्यम् यशस्यमायुष्यम् पुत्रभाग्यविवर्धनम् करोति लेखनादेव परार्थम् वा न संशयः यः करोत्युपदेशम् च नाम दत्तसहस्रकम् स च याति च सायुज्यम् श्रीमान् न संशयः पठनाश्रवणाद्वापि सर्वान् कामानवाप्नुयात् कल्चरत्वम् कार्यसिद्धिम् योगसिद्धिमवाप्नुयात् ब्रह्मराक्षसवेतालैः पिशाचैः कामिनी सुखैः पीडाकरैः सुखकरैः ग्रहैः दुष्टैर्न बाध्यते देवैः पिशाचैर्मुच्येत सदृच्चारणेन तु यस्मिन् देशे स्थितम् चैतत् पुस्तकम् दत्तनामकम् पञ्चयोजनविस्तारम् रक्षणम् नात्र संशयः सर्वबीजसमायुक्तम् स्तोत्रम् नाम सहस्रकम् सर्वमन्त्रस्वरूपम् च दत्तात्रेयस्वरूपकम् एकवारम् पठित्वा तु ताम्रपात्रे जलम् स्पृशेत् पीत्वा चेत् सर्वरोगैश्च मुच्यते नात्र संशयः स्त्रीवश्यम् पुरुषवश्यम् राजवश्यम् जयावहम् सम्पत्प्रदम् मोक्षकरम् पठे नित्यमतमृतः लीयन्तेऽस्मिन् प्रपञ्चार्थान् वैरिशोकाधिकारितः पठनात्तु प्रसन्नोऽहम् शङ्कराचार्य बुद्धिमान् भविष्यति न सन्देहः पठितः प्रातयो महान् उपदेशे सर्वयोगान् लम्बिकादिबहून् वरान् दत्तात्रेयस्ततेत्युक्त्वा स्वप्ने चान्तरधीयत स्वप्नाद्युत्थाय चाचार्यो विस्मयम् परमम् गतः स्वप्नोपदिष्टम् तम् स्तोत्रम् दत्तात्रेयेण योगिना सहस्रनामकम् दिव्यम् पठित्वा योगवान् भवेत् ज्ञानयोगयतित्वम् च परकाय प्रवेशनम् बहुविद्याकेचरत्वम् दीर्घायुस्तत्प्रसादतः तदारभ्य भुवि श्रेष्ठः प्रसिद्धश्च भवद्यति इति श्रीशङ्कराचार्य स्वप्नावस्थायाम्
दत्तात्रेयोपदिष्टम् सकलपुराणवेदोक्तप्रपञ्चार्थसारवत्स्तोत्रम् सम्पूर्णम्। ॐ शान्ति।